नमो नमः। भवतां समेषां संस्कारशाला यूट्यूब् चैनल् मध्ये स्वागतम् अस्ति। आगच्छन्तु वयं प्रीबोर्ड् परीक्षायाः 10वी कक्षायाः संस्कृतविषयस्य प्रश्नपत्रं हल कुर्मः। निर्देशाः: सर्वे प्रश्नाः साधनीयाः। द्वितीयं, प्रश्नानां सम्मुखे अङ्काः प्रदत्ताः। प्रश्न 1: उचितं विकल्पं चित्वा लिखत। क पठित्वा इत्यस्मिन् पदे प्रत्ययः अस्ति। अस्य सम्यक् उत्तरमस्ति ब त्वा। ख हतः इत्यस्मिन् पदे प्रत्ययः अस्ति। सम्यक् उत्तरमस्ति त स त। ग आदाय इत्यस्मिन् पदे प्रत्ययः अस्ति। उत्तरं ल्यप् द। अग्रे हसन् इत्यस्मिन् पदे प्रत्ययः अस्ति। उत्तरं द शत्रि। विचित्रः साक्षी अनयोः पदयोः विशेषणम् अस्ति। उत्तरं ब विचित्रः। अग्रे क्रुद्धः कृषिवलः अनयोः पदयोः विशेषणम् अस्ति। उत्तरम् अ क्रुद्धः। द्वितीयः प्रश्नः: रिक्तस्थानं पूरयत। क बलिवर्दः पदस्य पर्यायपदं वृषभः अस्ति। ख चक्षुस् पदस्य पर्यायपदं नेत्रम् अस्ति। ग पक्वः पदस्य पर्यायपदं कोमलः अस्ति। यद्यपि अत्र विलोमपदं स्यात्। घ सम्पन्नं पदस्य विलोमपदं विपन्नम् अस्ति। ङ पिता पुत्राय बाल्ये विद्याधनं यच्छति। च बुद्धिमती गहनकानने व्याघ्रं ददर्श। तृतीयः प्रश्नः: युग्ममेलनं कुरुत। अत्र पश्यन्तु मम। अस्य उत्तरमस्ति षष्ठीविभक्तिः एकवचनं। रामेण तृतीया विभक्तिः। लताः प्रथमा द्वितीया बहुवचनं। कस्मात् पंचमी विभक्तिः। प्र प्लस आचार्यः प्राचार्यः। अनु प्रति उपसर्गः अस्ति। चतुर्थः प्रश्नः: एकवाक्येन उत्तरं लिखत। गमधातोः लिट्लकारे प्रथमपुरुष द्विवचने रूपं भवति। गमिष्यतः। हसधातोः लट्लकारे प्रथमपुरुष बहुवचने रूपं किं भवति? हसन्ति। पठधातोः लोट्लकारे मध्यमपुरुष एकवचने रूपं भवति पठ। पाधातोः लङ्लकारे उत्तमपुरुष एकवचने रूपं भवति अपिवम्। तत्र नाम राजपुत्रः वसति स्म। अस्मिन् वाक्ये अव्ययपदं किम् अस्ति? उत्तरं तत्र। पच धातोः लट्लकारे मध्यमपुरुष एकवचने रूपं किं भवति? उत्तरं पचसि। पञ्चमः प्रश्नः: शुद्ध उत्तरे आम् अशुद्ध उत्तरे न लिखत। हिम् अग्रे आलयः इत्यत्र दीर्घसन्धि आम्
एकैकः इत्यत्र गुणसन्धिः भविष्यति न। तत् लीनः इत्यत्र सन्धिः तल्लीनः भविष्यति आम्। प्रतिदिनम् इत्यत्र द्वन्द्वसमासः अस्ति न। विद्यालयः इत्यत्र तत्पुरुषः समासः अस्ति आम्। माता पितरौ इत्यत्र द्वन्द्वसमासः अस्ति आम्। अधोलिखितानां प्रश्नानाम् उत्तराणि संस्कृतभाषया लिखत। केन समः बन्धुः नास्ति? अस्य उत्तरमस्ति उद्यमः समः बन्धुः नास्ति। अथवा नराणां प्रथमः शत्रुः कः? उत्तरं नराणां प्रथमः शत्रुः क्रोधः। सप्तमः प्रश्नः। कृषकः किं करोति स्म? कृषकः बलिवर्दाभ्यां क्षेत्रकर्षणं करोति स्म। अथवा कविः कुत्र सञ्चरणं कर्तुम् इच्छति? उत्तरं कविः एकान्ते कान्तारे सञ्चरणं कर्तुम् इच्छति। अष्टमः प्रश्नः। बुद्धिमती केन उपेता पितुर्गृहं प्रति चलिता? उत्तरं बुद्धिमती पुत्रद्वयोपेता पितुर्गृहं प्रति चलिता। अथवा अर्धबलस्य लक्षणं किम्? उत्तरं हृदिस्थानस्थितो वायुर्यदा वक्त्रं प्रपद्यते इति अर्धबलस्य लक्षणम्। नवमः प्रश्नः। भूकम्पस्य केन्द्रबिन्दुः कः जनपद आसीत्? उत्तरं भूकम्पस्य केन्द्रबिन्दुः कच्छ जनपदम् आसीत्। अथवा निर्धनः जनः कथं वित्तम् उपार्जितवान्? उत्तरं निर्धनः जनः भूरिपरिश्रमेण वित्तम् उपार्जितवान्। दशमः प्रश्नः। मयूरः कथं नृत्यमुद्रायां स्थितः भवति? उत्तरं मयूरः पिच्छान्नुद्घाट्य नृत्यमुद्रायां स्थितः भवति। अथवा वसन्तस्य गुणं कः जानाति? उत्तरं वसन्तस्य गुणं पिकः जानाति। एकादशः प्रश्नः। जननी कीदृशी भवति? उत्तरं जननी तुल्यवत्सला भवति। अथवा कीदृशं कर्म व्यायामसंज्ञितं कथ्यते? उत्तरम् आयासजननं कर्म व्यायामसंज्ञितं कथ्यते। द्वादशः प्रश्नः। वाच्यपरिवर्तनं कुरुत। कोऽपि द्वौ। क क्रुद्धः सिंहः धावति। कर्मवाच्यपरिवर्तनं कथं भविष्यति? क्रुद्धेन सिंहेन धाव्यते। ख त्वया सत्यं कथितं। कर्तृवाच्ये त्वं सत्यं कथयसि। ग लतया गीतं गीयते। कर्तृवाच्ये लता गीतं गायति। घ रामः पुस्तकं पठति। कर्मवाच्ये रामेण पुस्तकं पठ्यते। त्रयोदशः प्रश्नः। अधोलिखितानि वाक्यानि कः कं प्रति कथयति? कोऽपि द्वौ। क वस्तुतः वनराजः भवितुं तु अहमेव योग्यः। काकः कं प्रति कथयति? वानरं प्रति। अहं विशालकायः बलशाली पराक्रमी च। कः कं प्रति कथयति? गजः काकं प्रति। मम सत्यप्रियता तु जनानां कृते उदाहरणस्वरूपा। काकः पिकं प्रति। अरे अहिबुक् नृत्यातिरिक्तं का तव विशेषता? काकः मयूरं प्रति। चतुर्दशः प्रश्नः। प्रश्ननिर्माणं कुरुत। कोऽपि द्वौ। क पुत्रं द्रष्टुं सः प्रस्थितः। अत्र प्रश्ननिर्माणं भविष्यति पुत्रं द्रष्टुं कः प्रस्थितः? ख न्यायाधीशः बङ्किमचन्द्रः आसीत्। उत्तरं न्यायाधीशः कः आसीत्? तदिदानीं
भूकंपकारणं विचारणीयं तिष्ठति। उत्तरं प्रश्ननिर्माणं भविष्यति। तदिदानीं कस्य कारणं विचारणीयं तिष्ठति? घ तत्त्वार्थस्य निर्णयः विवेकेन कर्तुं शक्यः। प्रश्ननिर्माणं कस्य निर्णयः विवेकेन कर्तुं शक्यः, अथवा द्वितीयः प्रकारः तत्त्वार्थस्य निर्णयः केन कर्तुं शक्यः। पञ्चदशः प्रश्नः अधोलिखितेषु अशुद्धकारकवाक्यानां शुद्धं कुरुत कोऽपि द्वौ। सीता फलं खादसि अशुद्धमस्ति, शुद्धं कथं भविष्यति? सीता फलं खादति। त्वं मानुषात् बिभेति, तो त्वं मानुषात् बिभेसि सम्यक्। उत्तरं वृक्षेण पत्रं पतति। उत्तरं वृक्षात् पत्रं पतति। शिवं नमः। उत्तरं शिवाय नमः। षोडशः प्रश्नः अधोलिखितेषु गद्यांशेषु गद्यांशमेकस्य प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। तो पूर्वं गद्यांशं पठामः। इयमासीत् भैरवविभीषिका कच्छभूकम्पस्य पंचोत्तर-द्विसहस्र-ख्रीष्टाब्दे 2005 ईस्वीये वर्षे अपि कश्मीरप्रान्ते पाकिस्तानदेशे च धरायाः महाकम्पनं जातं, यस्मात् कारणात् लक्षपरिमिताः जनाः अकालकालः कवलिताः। प्रश्नः कदा कश्मीरप्रान्ते पाकिस्तानदेशे च धरायाः महाकम्पनं जातम्? उत्तरं 2005 ईस्वीये वर्षे काश्मीरे प्रान्ते पाकिस्तानदेशे च धरायाः महाकम्पनं जातम्। ख कति जनाः कालकवलिताः? उत्तरं लक्षपरिमिताः जनाः अकालकालकवलिताः। ग भूकम्पस्य अस्मिन् पदे का विभक्तिः? उत्तरं भूकम्पस्य अस्मिन् पदे षष्ठी विभक्तिः। अथवा विचित्रादैव गतिः। तस्यामेव रात्रौ तस्मिन् गृहे कश्चन चौरः गृहाभ्यन्तरप्रविष्टः। तत्र निहितामेका मञ्जूषाम् आदाय पलायितः। चौरस्य पादध्वनिना प्रबुद्धो अतिथिः चौरशङ्कया तमन्वधावत् अगृह्णाच्च। परं विचित्रम् अघटत्। चौरः एव उच्चैः क्रोशितुमारभत चोरोऽयं चोरोऽयम् इति। अत्र काश्चन त्रुटयः सन्ति। प्रश्नं पश्यामः। विचित्रा का? उत्तरं विचित्रा दैवगतिः। ख रात्रौ तस्मिन् गृहे कः गृहाभ्यन्तरप्रविष्टः? उत्तरं रात्रौ तस्मिन् गृहे कश्चन चौरः गृहाभ्यन्तरप्रविष्टः। ग चौरशङ्कया इत्यस्मिन् पदे का विभक्तिः? उत्तरं चौरशङ्कया इत्यस्मिन् पदे तृतीया विभक्तिः। सप्तदशः प्रश्नः अधोलिखितेषु पद्यांशयोः पठित्वा पद्यांशमेकस्य प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। पश्यन्तु। अवक्रता यथा चित्रे तथा वाची भवेद्यदि तदेवाहुः महात्मानः समत्वमिति तथ्यतः। प्रश्नः क वाची का भवेत्? उत्तरं वाची अवक्रता भवेत्। ख चिन्ते का भवेत्? चित्ते का भवेत्?
उत्तरं चित्ते अवक्रता भवेत्। ग भवेत् इत्यस्मिन् पदे कः लकारः अस्ति? उत्तरं भवेत् इत्यस्मिन् पदे विधिलिङ्गलकारः अस्ति। अथवा सेवितव्यो महावृक्षः फलच्छाया समन्वितः यदि दैवात् फलं नास्ति छाया केन निवार्यते? उत्तरं प्रश्नः का सेवितव्यः? उत्तरं महावृक्षः सेवितव्यः। सेवितव्यः ख फलच्छाया समन्वितः कः? उत्तरं फलच्छाया समन्वितः महावृक्षः। ग सेवितव्यः पदे कः प्रत्ययः? उत्तरं सेवितव्यः पदे तव्यत् प्रत्ययः। अष्टादशः प्रश्नः अधोलिखितयोः नाट्यांशयोः पठित्वा नाट्यांशस्य प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। पूर्वं नाटकं पठामः। काकः अट्टहास्यपूर्णेन स्वरेण। नाटकं पठामः। काकः अट्टहासपूर्णेन स्वरेण सर्वथा अयुक्तमेतत् यन्मयूर हंस कोकिल चक्रवाक शुक सारसादिषु पक्षिप्रधानेषु विद्यमानेषु दिवान्धस्य अस्य करालवक्त्रस्य अभिषेकार्थं सर्वे सज्जाः। पूर्णदिनं यावत् निद्रायमाणः एषः कथमस्मान् रक्षिष्यति? यदि हम इस प्रकार से धीरे धीरे संस्कृत के किसी भी पद्य को अथवा श्लोक को पढ़ेंगे तो अवश्य ही समझ में आएगा। प्रश्नः क निद्रायमाणः कः कथमस्मान् रक्षिष्यति? तो निद्रायमाणः एषः उलूकः कथमस्मान् रक्षिष्यति? ख सर्वथा अयुक्तमेतत् इति कः कथयति? सर्वथा अयुक्तमेतत् इति काकः कथयति। ग कः धातुः अस्ति अत्र? उत्तरं रक्षिष्यति इति धातुः अस्ति। अथवा पिकः उपहसन् कथं त्वं योग्यः वनराजः भवितुं यत्र तत्र का का इति कर्कशध्वनिना वातावरणम् आकुलीकरोषि न रूपं न ध्वनिरस्ति कृष्णवर्णं मेध्यामेध्यभक्षकत्वं कथं वनराजं मन्यामहे वयं। काकः अरे अरे किं जल्पसि? यदि अहं कृष्णवर्णः तर्हि त्वं किं गौराङ्गः? प्रश्नाः क यदि अहं कृष्णवर्णः तर्हि त्वं किं गौराङ्गः इति कः कथयति? उत्तरम् इति काकः कथयति। ख पिकः उपहसन् काकं प्रति किं कथयति? उत्तरं काकः उपहसन् पिकः उपहसन् कथयति कथं त्वं योग्यः वनराजः भवितुं। ग कथितम् इत्यस्मिन् पदे कः प्रत्ययः अस्ति? उत्तरं कथितम् इत्यस्मिन् पदे त प्रत्ययः अस्ति। नवदशः प्रश्नः एकोनविंशः प्रश्नः मञ्जूषातः समुचितं पदं चित्वा रिक्तस्थानानि पूरयत। कोऽपि त्रयः अस्ति। देवुलाख्यो ग्रामः। काकः मेध्यामेध्यभक्षकः भवति। पुत्रस्य दैन्यं दृष्ट्वा अहं रोदिमि। सर्वदा व्यायामः कर्तव्यः। फालद्वये विभक्ता भूमिः। इदानीं वायुमण्डलं भृशं प्रदूषितमस्ति। अग्रे अत्र सन्ति प्रश्नपत्रे समागतान् श्लोकान् विहाय
स्वपाठ्यपुस्तकात् सुभाषितद्वयं लिखत। तो आप कोई भी प्रश्नद्वयं सुभाषितद्वयं लेखितुं शक्नुवन्ति। आप कोई भी 2 श्लोक लिख सकते हैं अपनी पुस्तक से जो प्रश्न पत्र में ना आए हों। प्राचार्य के लिए प्रार्थना पत्र है, अथवा अपने मित्र के लिए 10वीं कक्षा में आपने प्रथम स्थान प्राप्त किया है उसके लिए शुभकामना के लिए है। 22 प्रश्नः अधोलिखितम् अपठितं गद्यांशं सम्यक् पठित्वा प्रश्नानाम् उत्तराणि संस्कृतभाषायां लिखत। संसारे जनाः सुखमिच्छन्ति, सुखं च धनेन एवं प्राप्तुं शक्यते, अतः धनोपार्जनस्य आवश्यकता भवति। यस्य पार्श्वे धनं भवति सः सुखेन शेते। निर्धनं पुरुषं तु मित्राणि अपि त्यजन्ति। चौर्येण कपटेन च प्राप्तं धनं विनाशकरं भवति। कृषिकर्मणा व्यापारेण परिश्रमेण च प्राप्तं धनं फलानि यद्धनं फलति तेनैव सुखं प्राप्यते। धनहीनोऽपि सुखी भवति, सुखं तु मनसा अनुभूयते। यत्र सन्तोषः तत्रैव वस्तुतः सुखं। प्रश्नाः क कुत्र जनाः सुखमिच्छन्ति? उत्तरं संसारे जनाः सुखमिच्छन्ति। ख काभ्यां प्राप्तं धनं विनाशकरं भवति? उत्तरं चौर्येण कपटेन च प्राप्तं धनं विनाशकरं भवति। ग वस्तुतः कुत्र सुखं वर्तते? वस्तुतः यत्र सन्तोषः तत्रैव सुखं वर्तते। प्राप्तुम् इत्यस्मिन् पदे कः प्रत्ययः अस्ति? उत्तरं प्राप्तुम् इत्यस्मिन् पदे तुमुन् प्रत्ययः अस्ति। 23 प्रश्नः अधोलिखितेषु एकं विषयं स्वीकृत्य संस्कृते निबन्धः लिखत। एतेषु कस्मिन्नपि एकस्मिन् विषये निबन्धः लेखनीयः। अस्तु, नमो नमः, धन्यवादः। यदि सम्यक् लगति चेत् लाइक शेयर सब्स्क्राइब कुर्वन्तु। नमो नमः, धन्यवादः।